అందరికీ నమస్కారం వైశాఖ శుద్ధ పంచమి శ్రీ శంకర భగవత్పాదుల జయంతి ఎన్నో స్తోత్రాలను మనకు అందించిన శ్రీ శంకరాచార్య స్వామికి హృదయపూర్వక పాదాభివందనాలు సమర్పిస్తూ శ్రీ శ్రీ వారు రచించిన శ్రీశంకరాచార్య వర్యం అనే స్థవం श्रीशिङ्कराचार्यवर्यम् सर्वलोकैकवन्द्यं भजे देशिकेन्द्रं श्रीशिङ्कराचार्यवर्यं सर्वलोकैकवन्द्यं भजे देशिकेन्द्रं श्रीशङ्कराचार्यवर्यम् धर्मप्रचारेति दक्षं योगिगोविन्दपादाप्तसन्न्यासदीक्षं दुर्वादिगर्वापनोदं पद्मपादादिशिष्यालि संसेव्यपादं श्रीशङ्कराचार्यवर्यम् सर्वलोकैकवन्द्यं भजे देसिकेन्द्रं श्रीशङ्कराचार्यवर्यं शङ्कादृदम्भोलिलीलं किङ्कराशेषशिष्यालिसन्त्रानशीलं बालार्कनिकाशचेलम् बोधिताशेषवेदान्तगूढार्धजालं श्रीशङ्कराचार्यवर्यम् सर्वलोकैकवन्द्यं भजे देसिकेन्द्रं श्रीशङ्कराचार्यवर्यम् रुद्राक्षमाला विभूषम् चन्द्रमौलीश्वराराधनावाप्ततोषं विद्राविताशेषदोषम् भद्रपूगप्रदं भक्तलोकस्य नित्यं श्रीशङ्कराचार्यवर्यम् सर्वलोकैकवन्द्यं भजे देसिकेन्द्रं श्रीशङ्कराचार्यवर्यं पापाटविचित्रभानुं ज्ञानदीपेन हार्धं तमोवारयन्तं द्वैपायनप्रीतिभाजम् सर्वता पापहामोघबबोधप्रदन्तं श्रीशङ्कराचार्यवर्यम् सर्वलोकैकवन्द्यं भजे देशिकेन्द्रं श्रीशङ्कराचार्यवर्यम् राजाधिराजाभिपूज्यम् रम्यशृङ्गाद्रिवासैकलोलं यतीर्यं रागेन्दुसम्काशवक्त्रम् रत्नगर्भे भवनुरक्तं श्रीशङ्कराचार्यवर्यम् सर्वलोकैकवन्द्यं भजे देसिकेन्द्रं श्रीशङ्कराचार्यवर्यम् श्रीभारती शङ्करार्यस्तवं यः भक्तियुक्तः सर्वमिष्टम् शङ्कराचार्यवर्यप्रसादेन तूर्णं श्रीशङ्कराचार्यवर्यं सर्वलोकैकवन्द्यं भजे देसिकेन्द्रं श्रीशङ्कराचार्यवर्यम् इति श्री शङ्कराचार्यस्तवः धन्यवादम्